नमस्ते प्रिय प्रेक्षकाः। अत्राहं त्रिग्रहयोगचर्चामेव करोमि। अत्र त्रिग्रहयोगे अन्तर्गताः ग्रहाः सूर्यः बुधः शुक्रश्च भवन्ति। एतेषां संयोगे जातः नरः कीदृशः भवति, अस्य स्वभावः कीदृशः भवति, स्वभाववैचित्र्यं वा न वा इत्यपि श्लोकेऽस्मिन् आचार्यः सविशदीकरोति। त्रिग्रहयोगस्य प्रधानयोगः भवति सूर्यबुधशुक्रयोगः। यतः सूर्यः बुधश्च समान्तरे एव सञ्चरति, शुक्रश्च अत्र आगच्छति चेत् अत्र योगविशेषः एव आचार्येण अत्र स्पष्टतया विशदीक्रियते। अहं प्रथमं श्लोकः पठामि। अधिदप्तो वाजाडो भ्रमणरुचिः प्रोक्षितो गुरुभिः स्त्रीहेतोः सन्तप्तः शशिसुतरविभार्गवैः सहितः। शशिसुतः इत्यस्य सौम्यः सोमपुत्रः चन्द्रपुत्रः बुधः इत्यर्थः। रविः सूर्यः भवति। भार्गवः इत्यस्य भृगुपुत्रः शुक्रः इत्यर्थः। अतः येषां संयोगे कीदृशं नरं जनयति इत्येव कल्याणवर्मा अस्मिन् श्लोके विशदीकरोति। अत्र त्रयाणां योगे जातः नरः अतितप्तः भवति, सः अत्यन्तं दुःखितः भवति इत्यर्थः। सः सन्तापयुक्तः भवति, दुःखितः भवति इत्यर्थः। सः वाचाडः भवति, सः स्वस्य परुषवाचा अन्यान् मानसिकरूपेण पीडयति। वाचाडः इत्यस्य वाग्दोषयुक्तः भवति इत्यर्थः। सः दुर्भाषणशीलः भवति इत्यर्थः। भ्रमणरुचिः, सः परिभ्रमणशीलः भवति, सः भ्रमणं करोति, परिभ्रमणशीलः भवति। प्रोक्षितो गुरुभिः, सः स्वस्य गुरुभिः प्रोक्षितः भवति। प्रहर्षेण उषितः प्रोक्षितः इत्यर्थः। सः स्वस्य गुरुभिः प्रोक्षितः भवति। स्त्रीहेतोः सन्तप्तः भवति, सः स्त्रियः हेतुना दुःखितः भवति। अस्य दुःखस्य मूलकारणं स्त्रियः एव। अतः अस्मिन् योगे स्त्रीहेतोः अस्य सम्बन्धिनी, अस्य समाजे अस्य स्थानं महिमा स्त्रीहेतोः एव विनश्यति इत्यर्थः। अतः तः तप्तः भवति स्त्रीहेतुना इत्यर्थः। एषः एव त्रिग्रहयोगस्य तात्पर्यः, अर्थः। धन्यवादः।